यदि हास्ति तदन्यत्र यन्ने हास्ति न तत्क्वचित्। श्री चरक संहिता सूत्रस्थान सप्तमोध्याय। पठन डॉक्टर जयश्री कुलकर्णी। अनुपठन डॉक्टर आरती जोशी। महर्षि पुनर्वसु शिष्येण अग्निवेशेन प्रणीता। महर्षि पुनर्वसु शिष्येण अग्निवेशेन प्रणीता। चरकेन संस्कृता दृढबलेन प्रतिसंस्कृता। चरकेन संस्कृता दृढबलेन प्रतिसंस्कृता। श्रीचरक संहिता सूत्रस्थानम्। श्रीचरक संहिता सूत्रस्थानम्। सप्तमोऽध्यायः। सप्तमोऽध्यायः। अथातो न वेगान् धारणीयम् अध्यायं व्याख्यास्यामः। अथातो न वेगान् धारणीयम् अध्यायं व्याख्यास्यामः। इतिहस्माह भगवान् आत्रेयः। इतिहस्माह भगवान् आत्रेयः। न वेगान् धारयेत् धीमान् जातान् मूत्रपुरीषयोः। न वेगान्धारये धीमान् जातान् मूत्रपुरीषयोः। न रेतसो न वातस्य न छर्द्यः शवतोर्न च। न रेतसो न वातस्य न छर्द्यः शवतोर्न च। नोद्गारस्य न जृम्भाया न वेगान् क्षुत्पिपासयोः। नोद्गारस्य न जृम्भाया न वेगान् क्षुत्पिपासयोः। न बाष्पस्य न निद्राया निश्वासस्य श्रमेण च। न बाष्पस्य न निद्राया निश्वासस्य श्रमेण च। एतान् धारयतो जातान् वेगान् रोगा भवन्ति ये। एतान् धारयतो जातान् वेगान् रोगा भवन्ति ये। पृथक् पृथक् चिकित्सार्थं तान्मे निगततः शृणु। पृथक् पृथक् चिकित्सार्थं तान्मे निगततः शृणु। बस्तिमेहनयोः शूलं मूत्रकृच्छं शिरोरुजा। बस्तिमेहनयोः शूलं मूत्रकृच्छं शिरोरुजा। विनामो वंक्षणानाः स्याल्लिङ्गं मूत्रनिग्रहे। विनामो वंक्षणानाः स्याल्लिङ्गं मूत्रनिग्रहे। स्वेदावगाहानभ्यङ्गान् सर्पिषश्चावपीडकम्। स्वेदावगाहानाभ्यङ्गान् सर्पिश्चावपीडकम्। सर्पिषश्चावपीडकम्। सर्पिषश्चावपीडकम्। स्वेदावगाहानभ्यङ्गान् सर्पिषश्चावपीडकम्। स्वेदावगाहानाभ्यङ्गान् सर्पिषश्चावपीडकम्। मूत्रे प्रतिहते कुर्यात् त्रिविधं बस्तिकर्म च। मूत्रे प्रतिहते कुर्यात् त्रिविधं बस्तिकर्म च। कुर्यात् त्रिविधं, दोनों उकार और इकार ह्रस्व। मूत्रे प्रतिहते कुर्यात् त्रिविधं बस्तिकर्म च। मूत्रे प्रतिहते कुर्यात् त्रिविधं बस्तिकर्म च। पक्वाशय शिरः शूलं वातवचोर् अप्रवर्तनम्। पक्वाशय शिरः शूलं वातवर्चो प्रवर्तनम्। पक्वाशय शिरः शूलं वातवर्चो प्रवर्तनम्। पक्वाशय शिरः शूलं वातवर्चो प्रवर्तनम्। पिण्डिकोद्वेष्टनाद्मानं पुरीषे स्याद्विधारिते। पिण्डिकोद्वेष्टनाद्मानं पुरीषे स्याद्विधारिते। स्वेदाभ्यङ्गावगाहाश्च वर्तयो बस्तिकर्म च। स्वेदाभ्यङ्गावगाहाश्च वर्तयो बस्तिकर्म च। हितं प्रतिहते वर्चस्यन्नपानं प्रवाथि च। हितं प्रतिहते वर्चस्यन्नपानं प्रमाथि च। मेढ्रे वृषणयोः शूलम् अङ्गमर्दो हृदिव्यथा। मेढ्रे वृषणयोः शूलम् अङ्गमर्दो हृदिव्यथा। भवेत् प्रतिहते शुक्रे विबद्धं मूत्रमेव च। भवेत् प्रतिहते शुक्रे विबद्धं मूत्रमेव च। तत्राभ्यङ्गोऽवगाहाश्च मदिराचरणायुधाः। तत्राभ्यङ्गोऽवगाहाश्च मदिराचरणायुधाः। शालिप्पयो निरूहश्च शस्तं मैथुनमेव च। शालिप्पयो निरूहश्च शस्तं मैथुनमेव च। शालिः विसर्ग। शालिप्पयो निरूहश्च शस्तं मैथुनमेव च। शालिप्पयो निरूहश्च शस्तं मैथुनमेव च। सङ्गो विन्मूत्रवातानामात्मानं वेदना क्लमः। सङ्गो विन्मूत्रवातानामात्मानं वेदनाक्लमः। जठरे वातजाश्चान्ये रोगः स्युर्वातनिग्रहात्।
जठरे वात जाश्चान्ये रोग्या स्यु वात निग्रहात रोगा स्यु स और स एक साथ जठरे वात जाश्चान्ये रोगा स्यु वात रोगा स्युर्वात निग्रहात जठरे वात जाश्चान्ये रोगा स्युर्वात निग्रहात स्नेह स्वेद विधिस्तत्र वर्तयो भोजनानि च स्नेह स्वेद विधिस्तत्र वर्तयो भोजनानि च पानानि बस्तयश्चैव शस्तं वातानुलोमनम् पानानि बस्तयश्चैव शस्तं वातानुलोमनम् कण्डुकोठारुचिव्यङ्ग शोथ पाण्डवामयज्वराः कण्डुकोठारुचिव्यङ्ग शोथ पाण्डवामयज्वराः कुष्ठरुल्लास विसर्पाच्छर्दि निग्रह जागदाः कुष्ठरुल्लास विसर्पाच्छर्दि निग्रह जागदाः भुक्त्वा प्रच्छर्दनं धूमो लंघनं रक्तमोक्षणम् भुक्त्वा प्रच्छर्दनं धूमो लंघनं रक्तमोक्षणम् रुक्षान्नपानं व्यायामो विरेकश्चात्र शस्यते रुक्षान्नपानं व्यायामो विरेकश्चात्र शस्यते मन्यास्तंभ शिरःशूलं अर्दिता अर्दितार्धाव भेदकौ मन्यासंभ शिरःशूलं अर्दितार्धाव भेदकौ इन्द्रियाणां च दौर्बल्यं क्षवतो स्याद्विधारणात् इन्द्रियाणां च दौर्बल्यं क्षवतो स्याद्विधारणात् तत्रोर्ध्वजतृकेभ्यङ्ग स्वेदो धूमस्सनावनः तत्रोर्ध्वजतृकेभ्यङ्ग स्वेदो धूमस्सनावनः हितं वातग्नमाद्यं च घृतं चोत्तरभक्तिकम् हितं वातग्नमाद्यं च घृतं चोत्तरभक्तिकम् माद्यं च हितं वातग्नमाद्यं च घृतं चोत्तरभक्तिकम् हितं वातग्नमाद्यं च घृतं चोत्तरभक्तिकम् हिक्काश्वासो रुचिः कम्पो विबन्धो हृदयोरसोः हिक्काश्वासो रुचिः कम्पो विबन्धो हृदयोरसोः उद्गारनिग्रहात्तत्र हिक्कायास्तुल्यमौषधम् उद्गार निग्रहात्तत्र हिक्कायास्तुल्यमौषधम् उद्गार निग्रहास्तत्र हिक्कायास्तुल्यमौषधम् उद्गार निग्रहात्तत्र हिक्कायास्तुल्यमौषधम् उद्गार निग्रहात्तत्र हिक्कायास्तुल्यमौषधम् विनामाक्षेप संकोचः सुप्तिः कम्पः प्रवेपनम् विनामाक्षेप संकोच सुप्ति कंप प्रवेपनम कंप प्रवेपनम कंप प्रवेपनम विनामाक्षेप संकोच सुप्ति कंप प्रवेपनम विनामाक्षेप संकोच सुप्ति कंप प्रवेपनम जृंभाया निग्रहात् तत्र सर्वं वातग्नम औषधम् जृंभाया निग्रहात् तत्र सर्वं वातग्नम औषधम् कार्श्य दौर्बल्य वैवर्ण्य अंगमर्दोरुचिर्भ्रमः कार्श्य दौर्बल्य वैवर्णम् अंगमर्दोरुचिर्भ्रमः क्षुद्वेग निग्रहात् तत्र स्निग्धोष्णं लघुभोजनम् क्षुद्वेग निग्रहात् तत्र स्निग्धोष्णं लघुभोजनम् कंठास्य शोषोबाधिर्यं श्रमः सादोरुदिव्यथा कंठास्य शोषोबाधिर्यं श्रमः सादोरुदिव्यथा पिपासा निग्रहात् तत्र शीतं तर्पणमिष्यते पिपासा निग्रहात् तत्र शीतं तर्पणमिष्यते प्रतिशायोक्षिरोगश्च रुद्रोगाश्चारुचिर्भ्रमः प्रतिशायोक्षिरोगश्च रुद्रोगाश्चारुचिर्भ्रमः बाष्पनिग्रहणात् तत्र स्वप्नो मद्यं प्रियः कथाः बाष्पनिग्रहणात् तत्र स्वप्नो मद्यं प्रियः कथाः जृम्भाङ्गमर्दस्तन्द्रा च शिरो रोगा रोगोक्षिगौरवम् जृम्भाङ्गमर्दं
जृम्भाङ्गमर्दस्तन्द्राच शिरोरोगोक्षि गौरवम् निद्राविधारणात्तत्र स्वप्नः संवाहनानि च निद्राविधारणात्तत्र स्वप्नः संवाहनानि च गुल्मरुद्रोगसम्मोह श्रमनिश्वासधारणात् गुल्मरुद्रोगसम्मोह श्रमनिश्वासधारणात् जायन्ते तत्र विश्रामो वातघ्नश्च क्रियाहिताः जायन्ते तत्र विश्रामो वातघ्नश्च क्रियाहिताः वेगनिग्रहजारोगाय एते परिकीर्तिताः वेगनिग्रहजारोगाय एते परिकीर्तिताः इच्छन्स्तेषान् अनुत्पत्तिं वेगान्नेतान्न धारयेत् इच्छन्स्तेषामनुत्पत्तिं वेगान्नेतान्न धारयेत् वेगान्नेतान्न धारयेत् इच्छन्स्तेषामनुत्पत्तिं वेगान्नेतान्न धारयेत् इच्छन्स्तेषामनुत्पत्तिं वेगान्नेतान्न धारयेत् इमांस्तु धारयेत् वेगान् हितार्थी प्रेत्यचेह च इमांस्तु धारयेत् वेगान् हितार्थी प्रेत्यचेह च साहसानां शस्तानां मनोवाक्काय कर्मणां साहसानां शस्तानां मनोवाक्काय कर्मणां लोभ शोक भय क्रोध मान वेगान् विधारयेत् लोभ शोक भय क्रोध मान वेगान् विधारयेत् नैर्लज्जेर्षातिरागाणाम् अभिध्यायाश्च बुद्धिमान् नैर्लज्जेर्षातिरागाणाम् अभिध्यायाश्च बुद्धिमान् परुषस्यातिमात्रस्य सूचकस्यानृतस्य च परुषस्यातिमात्रस्य सूचकस्यानृतस्य च वाक्यस्य कालयुक्तस्य वाक्यस्याकालयुक्तस्य धारयेद्वेगमुत्थितम् वाक्यस्याकालयुक्तस्य धारयेद्वेगमुत्थितम् देहप्रवृत्तिर्या काचित् विद्यते परपीडया देहप्रवृत्तिर्याकाचित् विद्यते परिपीडया देहप्रवृत्तिर्या काचित् विद्यते परपीडया स्त्रीभोगास्तेय हिंसाद्या तस्या वेगान् विधारयेत् पुण्यशब्दो विपापत्वान् मनोवाक्काय कर्मणाम् धर्मार्थकामान् पुरुषः सुखी भुङ्क्ते चिनोति च शरीरचेष्टाया चेष्टा स्थैर्यार्था बलवर्धिनी देहव्यायामसंख्याता मात्रयातां समाचरेत् लाघवं कर्म सामर्थ्यं स्थैर्यं दुःखसहिष्णुता दोषक्षयोग्निवृद्धिश्च व्यायामादुपजायते श्रमः क्लमः क्षयस्तृष्णा रक्तपित्तं प्रतामकः अतिव्यायामतः कासो ज्वरचर्दिश्च जायते स्वेदागमः श्वासवृद्धिर्गात्राणां लाघवं तथा श्वासवृद्धिर्गात्राणां लाघवं तथा
हृदयाद्युपरोधश्च इति व्यायामलक्षणम्। हृदयाद्युपरोधश्च इति व्यायामलक्षणम्। व्यायामहास्य भाष्याद्व ग्राम्य धर्म प्रजागरान्। व्यायामहास्य भाष्याद्व ग्राम्य धर्म प्रजागरान्। नोपचितानि सेवेत बुद्धिमानति मात्रया। नोचितानपि सेवेत बुद्धिमानति मात्रया। एतानेव विधांश्चान्यान् योतिमात्रं निषेवते। एतानेव विधांश्चान्यान् योतिमात्रं निषेवते। एतानेवं विविधांश्चान्यान् योतिमात्रं निषेवते। एतानेवं विविधांश्चान्यान् योतिमात्रं निषेवते। गजं सिंह इवाकर्षन् सहसा स विनश्यति। गजं सिंह इवाकर्षन् सहसा स विनश्यति। अतिव्यवाय भाराद्व कर्मभिश्चातिकर्षिताः। अतिव्यवाय भाराद्व कर्मभिश्चातिकर्षिताः। क्रोधशोकभयायासैः क्रान्ता ये चापि मानवाः। क्रोधशोकभयायासैः क्रान्ता ये चापि मानवाः। बालवृद्धप्रवाताश्च ये चोच्चैर्बहुभाषकाः। बालवृद्धप्रवाताश्च ये चोच्चैर्बहुभाषकाः। ते वर्जयेयुर्व्यायामं क्षुदितास्तृषिताश्च ये। ते वर्जयेयुर्व्यायामं क्षुदितास्तृषिताश्च ये। उचिता दहिता धीमान् क्रमशो विरमेन्नरः। उचिता दहिता धीमान् क्रमशो विरमेन्नरः। हितं क्रमेण सेवेत क्रमश्चात्रोपदिश्यते। हितं क्रमेण सेवेत क्रमश्चात्रोपदिश्यते। प्रक्षेपापचयेताभ्यां क्रमः पादांशिको भवेत्। प्रक्षेपापचयेताभ्यां क्रमः पादांशिको भवेत्। प्रक्षेपापचयेताभ्यां क्रमः पादांशिको भवेत्। प्रक्षेपापचयेताभ्यां क्रमः पादांशिको भवेत्। एकान्तरन्ततश्चोर्ध्वन्द्व्यन्तरन्त्र्यन्तरन्तथा। एकान्तरन्ततश्चोर्ध्वं ह्यन्तरं ध्यन्तरं तथा। द्व्यन्तरं सभी अनुस्वार न है। इस श्लोकार्ध का वैशिष्ट है सभी अनुस्वार न है। एकांतरंततश्चोर्ध्वं द्व्यन्तरन्त्यन्तरन्तथा। एकांतरंततश्चोर्ध्वं ह्यन्तरन्त्यन्तरन्तथा। द्व्यन्तरं ह नहीं है उसमें। ह्यन्तरं द्व्यन्तरं द्व्यन्तरं एकांतरंततश्चोर्ध्वं द्व्यन्तरन्त्यन्तरन्तथा। एकांतरंततश्चोर्ध्वं द्व्यन्तरन्त्यन्तरन्तथा। करेक्ट। द्व्यन्तरन्त्यन्तरन्तथा। क्रमेणापचिता दोषा क्रमेणोपचिता गुणाः। क्रमेणापचिता दोषा क्रमेणोपचिता गुणाः। संतो यान्ति पुनर्भावम् अप्रकम्प्या भवन्ति च। संतो यान्ति पुनर्भावम् अप्रकम्प्या भवन्ति च। समपित्तानिलः कफाः केचिद् गर्भादि मानवाः। समपित्तानिलः कफाः केचिद् गर्भादि मानवाः। दृश्यन्ते वातलः केचित् पित्तलः श्लेष्मलास्तथा। दृश्यन्ते वातलः केचित् पित्तलः श्लेष्मलास्तथा। तेषामनातुरः पूर्वे वातलाद्यः सदातुराः। तेषामनातुरः पूर्वे वातलाद्यः सदातुराः। दोषानुशयिताह्येषां देह प्रकृतिरुच्यते। दोषानुशयिताह्येषां देह प्रकृतिरुच्यते। विपरीतगुणस्तेषां स्वस्थवृत्तेर्विधिर्हितः। विपरीतगुणस्तेषां स्वस्थवृत्तेर्विधिर्हितः। समसर्वरसं सात्म्यं समधातुः प्रशस्यते। समसर्वरसं सात्म्यं समधातुः प्रशस्यते। द्वे अधः सप्त शिरसि खानि स्वेदमुखानि च। द्वे अधः सप्त शिरसि खानि स्वेदमुखानि।
सर्वाणि च मलायनानि बाध्यन्ते दुष्टैर्मात्राधिकैर्मलैः मलायनानि बाध्यन्ते दुष्टैर्मात्राधिकैर्मलैः मलवृद्धिं गुरुतया लाघवान् मलसंक्षयम् मलवृद्धिं गुरुतया लाघवान् मलसंक्षयम् मलायनानां बुद्ध्येत सङ्गोत्सर्गादतीव च मलायनानां बुद्धेत सङ्गोत्सर्गादतीव च तान् दोषलिङ्गैरादिश्य व्याधिन् साध्यानुपाचरेत् तान् दोषलिङ्गैरादिश्य व्याधिन् साध्यानुपाचरेत् तान् दोषलिङ्गै तान् दोषलिङ्गैरादिश्य व्याधिन् साध्यानुपाचरेत् तान् दोषलिङ्गैरादिश्य व्याधिन् साध्यानुपाचरेत् व्याधिहेतुप्रतिद्वन्द्वैर्मात्रा कालौ विचारयन् व्याधिहेतुप्रतिद्वन्द्वैर्मात्रा कालौ विचारयन् विषमस्वस्थवृत्तानामेते रोगास्तथा परे विषमस्वस्थवृत्तानामेते रोगास्तथा परे जायन्ते नातुरस्तस्मात् स्वस्थवृत्तपरो भवेत् जायन्ते नातुरस्तस्मात् स्वस्थवृत्तपरो भवेत् माधव प्रथमे मासि नभस्य प्रथमे पुनः माधव प्रथमे मासि नभस्य प्रथमे पुनः सहस्य प्रथमे चैव हारय दोषसञ्चयम् सहस्य प्रथमे चैव हारयेद्दोषसञ्चयम् स्निग्धस्विन्न शरीराणाम् ऊर्ध्वम् चादश्च नित्यशः स्निग्धस्विन्न शरीराणाम् ऊर्ध्वम् चादश्च नित्यशः भस्ति कर्म ततः कुर्यान्नस्य कर्म च बुद्धिमान् भस्ति कर्म ततः कुर्यान्नस्य कर्म च बुद्धिमान् यथा क्रमं यथा योग्यम् अत ऊर्ध्वं प्रयोजयेत् यथा क्रमं यथा योग्यम् अत ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि वृषयोगाश्च कलावित् रसायनानि सिद्धानि वृषयोगाश्च कालवित् रोगास्तथा न जायन्ते प्रकृतिस्थेषु धातुषु रोगास्तथा न जायन्ते प्रकृतिस्थेषु धातुषु धातवश्चाभिवर्धन्ते जरा मान्द्यमुपैति च धातवश्चाभिवर्धन्ते जरा मान्द्यमुपैति च विधिरेष विकाराणाम् अनुत्पत्तौ निदर्शितः विधिरेष विकाराणाम् अनुत्पत्तौ निदर्शितः निजानामितरेषां तु पृथगेवोपदिश्यते निजानामितरेषां तु पृथगेवोपदेश्यते पृथगेवोपदेक्षते पृथगेवोपदेक्षते निजानामितरेषां तु पृथगेवोपदेक्षते ये भूतविषवायवग्नि संग्रहारादिसंभवाः ये भूतविषवायवग्नि संप्रहारादिसंभवाः नृणानामागन्तवो रोगः प्रज्ञातेष्वपराध्यति नृणानामागन्तवो रोगः प्रज्ञातेष्वपराध्यति ईर्ष्या शोक भय क्रोध मान द्वेषादयश्च ये ईर्ष्या शोक भय क्रोध मान द्वेषादयश्च ये मनोविकारास्तेऽप्युक्ता सर्वे प्रज्ञापराधजाः मनोविकारास्तेऽप्युक्ता सर्वे प्रज्ञापराधजाः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः देशकालात्मविज्ञानं सद्वृत्तस्यानुवर्तनम् देशकालात्मविज्ञानं सद्वृत्तस्यानुवर्तनम् आगन्तूनाम् अनुत्पत्तौ एष मार्गौ निदर्शितः आगन्तूनाम् अनुत्पत्तौ एष मार्गो निदर्शितः प्राज्ञः प्रागेव तत्कुर्यात् हितं विद्यात्
तदात्मनः प्राज्ञः प्रागेव तत्कुर्याद् हितं विद्याददात्मनः विद्याद्यदात्मनः विद्याददात्मनः आप्तोपदेश प्रज्ञानं प्रतिपत्तिश्च कारणम् आप्तोपदेश प्रज्ञानं प्रतिपत्तिश्च कारणम् प्रतिपत्तिश्च कारणम् प्रतिपत्तिश्च कारणम् विकाराणाम् अनुत्पत्तौ अनुत्पन्नानाञ्च शान्तये विकाराणामनुत्पत्तौ उत्पन्नानां च शान्तये पापवृत्तवचस्सत्वा सूचकः कलयः कलहप्रियाः पापवृत्तवचस्सत्वा सूचकः कलहप्रियाः मर्मोपहासिनो लुब्धः परवृद्धिद्विषः शठाः मर्मोपहासिनो लुब्ध्वः परवृद्धिद्विषः शठाः परापवादरतः रतयश्चपला रिपुसेविनः परापवादरतयश्चपला रिपुसेविनः परापवादरतयश्चपला रिपुसेविनः परापवादरतयश्चपला रिपुसेविनः निर्गुणास्त्यक्तधर्माणः परिवर्ज्याः नराधमाः निर्गुणास्त्यक्तधर्माणः परिवर्जानराधमाः बुद्धिविद्यावयशीलधैर्यस्मृतिसमाधिभिः वृद्धोपसेविनो वृद्धः स्वभावज्ञागतव्यथाः वृद्धोपसेविनो वृद्धः स्वभावज्ञाग गतव्यथाः सुमुखः सर्वभूतानां प्रशान्ताः संशितव्रताः सुमुखः सर्वभूतानां प्रशान्ताः संशितव्रताः सेव्याः सन्मार्गवक्तारः पुण्यश्रवणदर्शनाः सेव्याः सन्मार्गवक्तारः पुण्यश्रवणदर्शनाः आहारचेष्टासुख सुखीर्प्रीत्याचेह च आहारचारचेष्टासु सुखार्थी प्रेत्यचेह च आहारचेष्टासुख सुर्थी प्रेत्याचेह च आहारचारचेष्टासु सुखार्थी प्रेत्यचेह च आहारचेष्टासु सुखार्थी प्रेत्यचेह च आहारचारचेष्टासु सुखार्थी प्रेत्यचेह च परं प्रयत्नमातिष्ठेत् बुद्धिमान् हितसेवने परं प्रयत्नमातिष्ठेत् बुद्धिमान् हितसेवने न नक्तं दधि भुञ्जीत न चाप्यघृतशर्करम् न नक्तं दधि भुञ्जीत न चाप्यघृतशर्करम् नामुद्गयूषन्नाक्षौद्रं नोष्णं नामलकैर्विना नामुद्गयूषं नाक्षौ उद्रम नौष्णम नामलकैर्विना सभी अनुस्वर न है नामुद्गयूषं नाक्षौद्रं नौष्णं नामलकैर्विना नामुद्गयूषं नाक्षौद्रं नौष्णं नामलकैर्विना ज्वराश्रुः पित्तविसर्प कुष्ठपाण्ड्वामय भ्रमान् ज्वराश्रुः पित्तविसर्प कुष्ठपाण्ड्वामय भ्रमान् प्राप्नुयात् कामलाञ्चोग्रां विधिं हित्वा दधिप्रियः प्राप्नुयात् कामलाञ्चोग्रां विधिं हित्वा दधिप्रियः तत्र श्लोकाः वेगावेगसमुत्थाश्च रोगास्तेषाञ्च भेषजम् वेगावेगसमुत्थाश्च रोगांस्तेषाञ्च भेषजम् तेषाञ्च भेषजम् तेषाञ्च भेषजम् वेगावेगसमुत्थाश्च रोगास्तेषाञ्च भेषजम् वेगावेगसमुत्थाश्च रोगास्तेषाञ्च भेषजम् येषां वेगाविधार्याश्च यदर्थं यद्हिताहितम् येषां वेगाविधार्याश्च यदर्थं यद्हिताहितम् उचिते चाहिते वर्जे सेव्ये चानुचिते क्रमः उचिते चाहिते वर्जे सेव्ये चानुचिते क्रमः यथा प्रकृतिचाहारो मलायनगदौषधम् यथा प्रकृतिचाहारो मलायनगदौषधम् भविष्यताम् अनुत्पत्तौ रोगाणाम् औषधञ्च यत्
भविष्यतामनुत्पत्तौ रोगाणाम औषधं चयत् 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 वर्जः सेव्याश्च पुरुषा धीमतात्मसुखार्थिना वर्जः सेव्याश्च पुरुषा धीमतात्मसुखार्थिना विधिना दधि सेव्यञ्च येन यस्मात् तदत्रिचः विधिना दधि सेव्यञ्च येन यस्मात् येन यस्मात् तदत्रिजः न वेगान् धारणे ध्याये सर्वमेवान्वदन् मुनिः न वेगान् धारये ध्याये सर्वमेवान्वदन् मुनिः न वेगान् धारणे ध्याये सर्वमेवान्वदन् मुनिः न वेगान् धारणे ध्याये सर्वमेवान्वदन् मुनिः इत्यग्निवेशकृते तन्त्रे चरक प्रतिसंस्कृते श्लोकस्थाने न वेगान्धारणीयो नाम सप्तमोऽध्यायः इति अग्निवेशकृते तन्त्रे चरक प्रतिसंस्कृते श्लोकस्थाने न वेगान्धारणीयो नाम सप्तमोऽध्यायः ॐ तत्सद्ब्रह्मार्पणमस्तु ॐ तत्सद्ब्रह्मार्पणमस्तु मिलते हैं जल्द ही अगले अध्याय के मूल ग्रंथ पठन के साथ शुभम भवतु थैंक्स फॉर वॉचिंग